ओम श्री गुरुभ्यो नमः। हरिः ओम। नेत्रादन्यां केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, शङ्करनाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दक्षिताय नमः, नरसिंहाय नमः, अष्टाय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तु पदपिशाचाः एते बालकाः एते श्यामविलोचनं ब्रह्मब्रह्मगणार्वेत्। ॐ भो भुवः ॐ शिवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ सत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्समृतं ब्रह्मभुवर्गोस्रं श्रीभगवदाग्नेय भगवत्त्रिचतं सुखे सोपने द्वितीयमुहूर्ते श्रीमहाविष्णोराग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीप्लव शुभकृत्नां संवत्सरे शुभपक्षे शुभदो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं नामधेयनिष्ठायाम् अस्यां सुभद्र यजमानस्य गोत्रस्य नाम्न्यस्य गौतमसगोत्रस्य गोपालाचरणस्य सत्यवतीनाम्न्यस्य यामनिनाम्न्यस्य धामिनीनाम्न्यस्य सहकुटुम्बानां गौतमसगोत्रस्य मणिरामाचरणाम्न्यस्य लक्ष्मीनरसम्मानाम्न्यस्य सहकुटुम्बानां गौतमसगोत्रस्य कृष्णमाचरणाम्न्यस्य सूर्यमणिनाम्न्यस्य ऐश्वर्यानाम्न्यस्य हेमन्तनाम्न्यस्य सहकुटुम्बानां ब्रह्मर्षिगोत्रस्य अमर्दीप्नाम्न्यस्य कल्याणिनाम्न्यस्य अक्षतलक्ष्मीनाम्न्यस्य ऋतिकानां सहकुटुम्बानां सनातनगोत्रस्य अशोकचरणाम्न्यस्य लक्ष्मीबानं सन्तोषकुमारां नवज्योतिनाम्न्यस्य कार्तिकेयनाम्न्यस्य भानुप्रियाणां स्वातीनां सहकुटुम्बानां उपनीलगोत्रस्य अशोकयादवनाम्न्यस्य रूपारिणाम्न्यस्य कौशिकनाम्न्यस्य तुरल्यादवनाम्न्यस्य सहकुटुम्बानां सुपर्णसगोत्रस्य चन्द्रमूर्तिनाम्न्यस्य वैशालिनां सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणं श्रीदेवीनां साई मनस्विनां साई मनोज्ञानां सहकुटुम्बानां शिरसालगोत्रस्य नारायणनाम्न्यस्य अन्नपूर्णनाम्न्यस्य शशाङ्कनाम्न्यस्य कृष्णसायिनाम्न्यस्य सहकुटुम्बानां पालकुलगोत्रस्य कृष्णरेड्डाम्न्यस्य उमानाम्न्यस्य साईप्रदं सहकुटुम्बानां मेघनालगोत्रस्य शिरचन्द्ररेड्डां सुप्रियानां सुविकानाम्न्यस्य भगवान् रेड्डां शोभानां सहकुटुम्बानां कृतनालगोत्रस्य हर्षवर्धन रेड्डाम्न्यस्य महेशं नरसिंहरेड्डं इन्दुमदनं सहकुटुम्बानां साङ्ख्यांसगोत्रस्य श्रीशरणाम्न्यस्य विजयलक्ष्मीनाम्न्यस्य श्रीकान्तराम्न्यस्य अनुशराम्न्यस्य वड्डिकानां श्रीनाथां वेङ्कटश्रमदिनं सहस्रं सात्विकं सहकुटुम्बं तिरुकुणलगोत्रस्य महिपाल्रेड्डाम्न्यस्य मन्दिरानन्द ईश्वरेड्डां कवितनं सहकुटुम्बानां सौरजगणगोत्रस्य मनोचारिणाम्न्यस्य सुजातानाम्न्यस्य कृष्णानाम्न्यस्य बालाजीवेङ्कटनं सहकुटुम्बानां दामोदरगोत्रस्य वेङ्कटरमणानाम्न्यस्य लक्ष्मीनाम्न्यस्य सहकुटुम्बानां अपोनस्य गोत्रस्य वंशीकृष्णानाम्न्यस्य हिमदयां सहकुटुम्बानां वैद्युतिमहर्षिगोत्रस्य विजयकुमारनाम्न्यस्य विष्णुवर्णिकानाम्न्यस्य जीवानसूर्याणां सहकुटुम्बानां विग्रशट्टगोत्रस्य विकासनाम्न्यस्य पावनिनाम्न्यस्य लक्ष्मीश्रीणां वैभवानां सहकुटुम्बानां अक्षतलगोत्रस्य भानुशङ्करनायडुनाम्न्यस्य नीतानायडुनाम्न्यस्य रवि आनन्दनायडुं तनिजानायडुं सहकुटुम्बानां मेलुपालगोत्रस्य मल्लेशनाम्न्यस्य नागमणिनाम्न्यस्य परमेश्वरां साहित्यानां माधवानां सहकुटुम्बानां विपुलगोत्रस्य नागवेङ्कटसन्दीपानाम्न्यस्य मौनिकानाम्न्यस्य ज्ञानचैतन्यानाम्न्यस्य वेङ्कटरामनाम्न्यस्य श्यामलानां सहकुटुम्बानां क्षणकुलगोत्रस्य नरेशनाम्न्यस्य नागराणीनाम्न्यस्य महेश्वरं सात्विकं च मन्विकं च मनं सहकुटुम्बानां पैडिपालगोत्रस्य बाबुराणां च शिवकुमारेण कृष्णकरणां विनयकार्तिनं दीप्तिमानां कियानां रोहितानां सहकुटुम्बानां पद्मिनीगोत्रस्य सत्यनारायणं चन्द्रकरणं नवीनकुमारं सुनीतानां सहर्षं च लक्ष्मीनां सहकुटुम्बानां यालकुलगोत्रस्य मोहनरेड्डाम्न्यस्य वाणीनाम्न्यस्य ऋषिकेशरेड्डां सहकुटुम्बानां तिरुकुणलगोत्रस्य वेणुगोपालरेड्डाम्न्यस्य उमादेवीनाम्न्यस्य हर्षवर्धनरेड्डाम्न्यस्य हरिवर्धनरेड्डां सहकुटुम्बानां पद्मिनीगोत्रस्य शिवप्रसादनाम्न्यस्य स्वातीनाम्न्यस्य सौर्यतेजनां च सुब्बाराणाम्न्यस्य वेङ्कटरमणानाम्न्यस्य सहकुटुम्बानां भारतगोत्रस्य फणिरामनाम्न्यस्य शेषुनाम्न्यस्य वेङ्कटश्रीकान्तां सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनाम्न्यस्य अनितानाम्न्यस्य शशिधरगौड सतीशगौड सुचरितानाम्न्यस्य आदित्यगौडनाम्न्यस्य कृतिकानाम्न्यस्य विनयकुमारगौडनां समन्तिकानां सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनाम्न्यस्य कृतिकानाम्न्यस्य राधिकानाम्न्यस्य सौम्यानां विजयसाईगौडनां द्रव्यां सहकुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणगौडनां स्वरूपिणाम्न्यस्य साहित्यजगौडं सङ्गीतानां सहकुटुम्बं जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनाम्न्यस्य अरुणानाम्न्यस्य फल्गुनानां सहकुटुम्बानां रामानुजगोत्रस्य सन्दीपनाम्न्यस्य श्रावणीनाम्न्यस्य श्रेयां साईनां सहकुटुम्बानां भास्करब्रह्मर्षिगोत्रस्य नागराजनाम्न्यस्य श्रीलतानां शिवकुमारां च आकाङ्क्षाणां सहकुटुम्बानां रघुकुलगोत्रस्य चन्द्रमौलिनां च बकुलादेवीनाम्न्यस्य पृथ्वीनाम्न्यस्य पुष्पाणां च देवीनां सहकुटुम्बानां नागस्य गोत्रस्य ज्ञानस्वरूपपात्राणां च प्रवारिणां मेयानां सहकुटुम्बानां मेधुनकुलगोत्रस्य ईश्वररावणांस्य सत्यवतीनाम्न्यस्य लोकेशं च गुरुचरणां सह मीरानाम्न्यस्य किशोरनाम्न्यस्य श्रीलतानां च निखिलानां निखितानां गान्धिनां च नेतविजयश्रीणां सहकुटुम्बानां मातृगोत्रस्य सूर्यनारायणमूर्तिनाम्न्यस्य करुणाश्रीणां सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनां च वीर्याणां च ऋत्विकानां च सहकुटुम्बानां जिलकरगोत्रस्य। पवन कुमारं स पद्मावती किरणमणि चन्दनं सहकुटुम्बं मुक्तिनगरगोत्रस्य शिवशङ्करेण्णं जोषणन्यस्य साई सीतानां सविनानं सहकुटुम्बानां वसिष्ठमहाशिवगोत्रस्य किरणकुमारं च प्रियाङ्कानन्दस्य ईप्सितानां च जयरावणं सहकुटुम्बं दक्षिणमहागोत्रस्य शङ्कररां च लक्ष्मीदेवीनां च मनोहरन्यस्य भानुतेजनां मिहिरानां च गौतमं सहकुटुम्बानां मार्कण्यगोत्रस्य अच्युतरणं सुवर्णं संहितं जलितानां सहकुटुम्बानां पार्थिवसुगोत्रस्य साम्बशिवदीपज्ञं शरदनं श्राव्यनं श्रुतीनं प्रभादेवीनं सहकुटुम्बानां वसिष्ठमहाशिवगोत्रस्य साहित्यनिष्ठान्यस्य श्रावणं श्रीहानं सहकुटुम्बानां मार्कण्यगोत्रस्य राममोहनरावणं च रेणुकानं साहित्यक्षणं प्रीतिनं सहकुटुम्बानां चन्द्रकलगोत्रस्य नटराजकुमारं ललितनं च वेङ्कटम्मानं सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामाशरणं माधवनं सहकुटुम्बानां भार्गवगोत्रस्य रवीन्द्रनाथस्य रामनिगणं सहकुटुम्बानां मातृगोत्रस्य एयं मन्दिरं लक्ष्मीदिव्यानं लक्ष्मीदक्षिणं सहकुटुम्बं निरूरगोत्रस्य रवीन्द्रनाथरेणं सुभाषनिहारिकरेणं च कार्तिकरेणं दामोदरपर्णं नागलक्ष्मीनं सहकुटुम्बानां कश्यपऋषिगोत्रस्य नूतन अभिषणं सहकुटुम्बानां कश्यपऋषिगोत्रस्य प्रवीणकुमारनां अमानां ऋतुनां मानसिनं सहकुटुम्बानां मुख्यमठगोत्रस्य सरोजिनीबायिनां भाग्यानां श्रीनिवासनं कवितानं सिद्धार्थनं सहस्रं सहकुटुम्बानां सौरगोत्रस्य इन्दिराबायिनां मोहन शिवकुमारं श्रुतीनाम् अभिषेकं सहकुटुम्बानां पुरिगोत्रस्य राजेन्द्रनाथस्य निर्मलानां नितेशं गणेशं सहकुटुम्बानां गुरुसारगोत्रस्य अभिषेकं रेणुकानां अदित्रीणां तर्याङ्कं सहकुटुम्बानां भारतगोत्रस्य चतुषाणां च मानसविनायकं सहकुटुम्बानां मार्कण्यगोत्रस्य श्रीकान्तं च महेश्वरनन्दस्य अक्षित्रं आरुष्टं सहकुटुम्बं सौरगोत्रस्य विश्वनाथ प्रताप्यादनन्दस्य सदनानन्दस्य श्रेयांस निधीक्षेदनं सहकुटुम्बानां पुष्पगोत्रस्य अशोककुमारं शारदानं महेशं विठ्ठलेनं दियानं स्मितानं सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णनाम्यस्य मञ्जुलानाम्यस्य नीरदानं तेजस्विनं मेधस्विनं देवान्नं सहकुटुम्बानां बलपुरुषगोत्रस्य सत्यवतीदेवीनाम्यस्य फणिकुमारं च श्रीगौरीणां च निष्करां च अर्जुननाम्यस्य पार्थसारथिनाम्यस्य रम्यस्वातीनाम्यस्य श्रीरामनां सहकुटुम्बानां दोदाटगोत्रस्य लीलानन्दनाम्यस्य वरलक्ष्मीनाम्यस्य वाणीचन्दनाम्यस्य नागराजयातनं सहकुटुम्बानां पुरमालगोत्रस्य रोशन्नाम्यस्य इन्दुनाम्यस्य अक्षरं निष्ठानं सहकुटुम्बानां कन्नगोडगोत्रस्य साईकरणाम्यस्य प्रतिभानि षण्मुखनन्दनं सहकुटुम्बानां भूधरगोत्रस्य नरसिंहानाम्यस्य विजयलक्ष्मी चन्द्रशेखरनदनं सहकुटुम्बानां भूधरगोत्रस्य गीतश्रीणां च राजनाम्यस्य चन्द्रहाश्रीणां च पुनर्नवीनं सहकुटुम्बानां भारद्वाजगोत्रस्य रतनबालाजनं सन्ध्यानं अश्वनं मत्स्यधरं कार्तिकेयराजनं सहकुटुम्बं जमदग्निगोत्रस्य शङ्कररामनाम्यस्य शोभारण शिवकुमारं राधिकरं मातृं महेशं तुर्याणं सहकुटुम्बानां कौलिन्यगोत्रस्य जयगङ्गोनाम्यस्य राणीनाम्यस्य रविकुमारं च लिखितनाम्यस्य हर्षवर्धनं सहकुटुम्बं चन्द्रपालगोत्रस्य हरिप्रसादरेड्नाम्यस्य ज्योतिनं जितेन्द्र प्रसादरेड्डी महेन्द्रप्रसादरेड्डं सहकुटुम्बानां परशुरामगोत्रस्य जयकुमारं लतादेनं सारथनं आर्यनं सहकुटुम्बानां कौलिन्यगोत्रस्य वासुगोनाम्यस्य काव्यनाम्यस्य प्रणमिनान्येश्वरं सहकुटुम्बानां अरट्टगोत्रस्य हनुमन्तरावनाम्यस्य लक्ष्मीनाम्यस्य पार्थानाम्यस्य स्वातीनाम्यस्य रुक्मिणम् आदित्यनं सहकुटुम्बानां सनातनगोत्रस्य रघुचरिणाम्यस्य लावणं दीपकं पवनं सिन्धुचरणं सहकुटुम्बानां सनातनगोत्रस्य लोकश्रीणां शरण्यस्य वेनलानां लियाम्बानां सहकुटुम्बानां पुनगुणगोत्रस्य कोटीश्वररामं केशकुमारिणाम्यस्य वेङ्कटसायिनं सच्चिदानं सहकुटुम्बानां गाधीगोत्रस्य सन्ध्याराणीनाम्यस्य रवीनां च भास्करं सहकुटुम्बानां पालकैगोत्रस्य सोमयानं स्वरूपादेवं शरण्यनाम्यस्य नितेशानाम्यस्य दिनेशनं सहकुटुम्बानां शिवगोत्रस्य साईकरणं हेमन्तनं च शैलजनं पद्मनं सहकुटुम्बानां मधुरपालगोत्रस्य सुधाकरणाम्यस्य सरोजनाम्यस्य वंशीर्षान्यस्य हरिदेवेन स्वरादेवनं मयूखानं सहकुटुम्बानां टङ्गुटुर्गोत्रस्य वरुणकुमारेड्डं सुष्मन् कन्यानं मदनमोहनरेड्डं च भूलक्ष्मीदेवनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य धनशेखरं गौणाम्यस्य राजेश्वरनाम्यस्य हर्षवर्धन गौणां सहकुटुम्बानां सनातनगोत्रस्य सिद्धार्थनाम्यस्य प्रियदर्शनं च शोभारणं सहकुटुम्बानां मोदनार्लगोत्रस्य राम भोपालरेड्डस्य श्रावणस्य गोवर्धनरेड्डं च विजयलक्ष्मणं सहकुटुम्बानां मार्कण्यगोत्रस्य वेणुगोपालाम्यस्य वाणेश्वरनाम्यस्य विनेत्रं दत्तशनं सहकुटुम्बानां कुमारगोत्रस्य अच्युतरेड्डस्य पद्मनाम्यस्य राजेश्वरं नमतां सहकुटुम्बानां कृतपालगोत्रस्य रविशङ्करं जयनाम्यस्य महेश्वरं विजयलक्ष्मणं सहकुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनाम्यस्य निर्माणं दव्यजनं सहकुटुम्बानां भारद्वाजगोत्रस्य मधुनारायणं च निखिलानाम्यस्य सहकुटुम्बानां काश्यपस्य रमादेवीनाम्यस्य मनोजनाम्यस्य सूर्यारामनाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पन्नामराजशर्मानाम्यस्य मीनाक्षीदेवीनां तेजस्विनं सहकुटुम्बानां टङ्गुटुर्गोत्रस्य सन्तोषरेड्डिनाम्यस्य उषश्रीणाम्यस्य हंसनीरेड्डं च ब्रिजरेड्डं सहकुटुम्बानां कौण्डिन्यगोत्रस्य कासनगौणाम्यस्य साईज्योतिनं दीपनं दक्षिणं सावित्रिणं सहकुटुम्बानां मुनुगोडगोत्रस्य वीरप्रवीणं जितेन महाराष्ट्र निर्वाणं सहकुटुम्बानां शिवगोत्रस्य अन्तर्कुमारराम्यस्य चण्डानां सूर्यकुमारं कार्तिकेयनं सहकुटुम्बानां नागेन्द्रमहाश्वतस्य रञ्जितकुमारराम्यस्य मनीषानां च रेणुकानाम्यस्य धीर्णाम्यस्य ध्रुवनाम्यस्य गौतमकुमारं सहकुटुम्बानां महाराष्ट्रगोत्रस्य फणिकुमारराम्यस्य सौजन्यनां च वेङ्कटनागेशं सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रराम्यस्य सुरेखनाम्यस्य। शिवरामकृष्णप्रसादनाम्नस्य श्रुतीनं च बालाजीप्रसादनं कलावतीनं सहकुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनाम्नस्य वाणीनाम्नस्य सृजन्वर्मनाम्नस्य लक्ष्मीश्रुतीनाम्नस्य अयान्नाम्नस्य ऋषीणां सहकुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटसोमराजनां च शिल्पानां च धियानां च अर्जुनां सहकुटुम्बानां श्रीवत्सलगोत्रस्य जगन्मोहनरावनाम्नस्य भावनां साईमानसानां भारतीनां सहकुटुम्बानां राजनालगोत्रस्य श्रीकल्याणनाम्नस्य सुधाराणीनाम्नस्य श्रीवैष्णवीनां सहकुटुम्बानां रेणुलगोत्रस्य अश्विन् रेड्डिनाम्नस्य पावनिनाम्नस्य टीं रेड्डिनां च रियान्स् रेड्डिनां सहकुटुम्बानां पीतलगोत्रस्य राकेशं सहकुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसादनाम्नस्य सुब्बलक्ष्मीनाम्नस्य यशवन्त वेङ्कटसाईकुमारस्य श्यामिका गौरीप्रियाणां सहकुटुम्बानां सुवर्णगोत्रस्य अग्निमित्राणां श्रुतीनाम्नस्य आरक्षण ज्ञानेश्वरं रत्नमानां सहकुटुम्बानां परिकीगोत्रस्य अरुणकुमारनाम्नस्य बबीतानां गुणाद्यानां गुणवर्धनां सहकुटुम्बानां परिकीगोत्रस्य अनिलकुमारनाम्नस्य सत्यसत्नानां निरीक्षणं सुबन्धिकरणं चन्द्रकरणं सहकुटुम्बानां चिरुकुलगोत्रस्य मोहन रेड्डिनाम्नस्य सुचितानाम्नस्य श्रीलवनेत्रानाम्नस्य श्रीलक्षणानाम्नस्य राजारेड्डिनां सहकुटुम्बानां कमण्डलगोत्रस्य रय्ये गौणाम्नस्य रङ्गम्मानां साईरामानां तुलसीनां सहकुटुम्बानां सिरिचट्लगोत्रस्य वेङ्कटगोचरं कार्तिकनाम्नस्य मधुरिमानाम्नस्य महालक्ष्मी साईकृतीनाम्नस्य श्रीनिवासरावणाम्नस्य सत्यवतीनां सहकुटुम्बानां कापरवेणुगोत्रस्य राधेयनाम्नस्य नियम्मानाम्नस्य कृष्णानाम्नस्य गङ्गामणिनाम्नस्य श्रीकान्तनाम्नस्य मुरळीनां ज्योत्स्नानां सहकुटुम्बानां पथिकामगोत्रस्य राधाकृष्णस्य ममदां दीपकानाम्नस्य वैशालीनाम्नस्य वेङ्कटरावणाम्नस्य लीलानाम्नस्य सहकुटुम्बानां पशुकुलेटिगोत्रस्य श्रीकान्तनाम्नस्य ममतानां श्रियानाम्नस्य मुकुन्दनां अनुराधानां सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीनिवासराजनाम्नस्य कृष्णकुमारनाम्नस्य ऋषिकेशनाम्नस्य श्रीलक्ष्मणं नवीनाम् अभिज्ञानां सहकुटुम्बानां रेचण्डगोत्रस्य चन्द्रशेखररेड्डाम्नस्य माधुरीनाम्नस्य साईकृष्णरेड्डाम्नस्य वज्रमानं सहकुटुम्बानां पाळदेगरगोत्रस्य पुण्डय्यनाम्नस्य हेमलतां सिद्धार्थशैलेन्द्रनाम्नस्य भार्गवीनाम्नस्य चारुहसनं चुरतेजनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौणाम्नस्य रजितानाम्नस्य हर्षवर्धनाम्नस्य प्रणयनां सहकुटुम्बानां जयशेषगोत्रस्य प्रभाकरेड्डाम्नस्य बालेश्वरीनाम्नस्य नागेश्वरीनां सहकुटुम्बानां कौण्डिन्यमणिगोत्रस्य नरसिंहानाम्नस्य सुमित्रलक्ष्मीवर्धनस्य गीतानाम्नस्य वेदानाम् आराध्यानां सहकुटुम्बानां पुलिगोड्डगोत्रस्य दొడ్డ వెంకటేశ్వరనామ్నస్య వెంకటరత్నామ్నస్య రమేశం సహకుటుంబానాం సనాతనగోత్రస్య శ్రీనివాసనామ్నస్య పూర్ణిమానామ్నస్య రాహుల్నామ్నస్య రమేశ్వరం సహకుటుంబానాం బలిశెట్లగోత్రస్య వెంకటేశ్వరనామ్నస్య వెంకటసాయి చైతన్యానం సహకుటుంబానాం మురాకడగోత్రస్య విజయకుమారనామ్నస్య నాగలక్ష్మణం సంతోష్ కుమారనామ్నస్య అనూషానామ్నస్య సాన్వీనామ్నస్య శ్రేయానాం సాయికిరణాం చ రాజేశ్వరణాం సహకుటుంబానాం గుంటకులగోత్రస్య నాగరాజనాం చ కృష్ణవేణామ్నస్య వినీతనామ్నస్య అక్షితానాం చ రమరాంబానాం సహకుటుంబానాం గిరిరాజులగోత్రస్య శ్రీనివాసరావణామ్నస్య ధనలక్ష్మీనామ్నస్య ఆదిత్యనామ్నస్య పార్థసారథినామ్నస్య సహకుటుంబానాం కౌండిన్యగోత్రస్య సునీల్నామ్నస్య శ్రీకాళనామ్నస్య ధీరజ్నామ్నస్య సంజనానాం సహకుటుంబానాం పెంకటేశ్వరగోత్రస్య విజయగోపాలనామ్నస్య లక్ష్మీకుమారనామ్నస్య శరత్చంద్రనామ్నస్య లాస్యానామ్నస్య సిద్ధాంత జయచంద్రనాం సహకుటుంబానాం సుతీష్ణ సూర్యగోత్రస్య నాగభూషణం లలితనామ్నస్య వీరేంద్రనామ్నస్య సుమన్ శ్రీనామ్నస్య అశ్వత్నామ్నస్య అనీష్నామ్నస్య అద్యనామ్నస్య అయాన్షం సహకుటుంబానాం వేపగోత్రస్య కుమారబాబునామ్నస్య ప్రశాంతినామ్నస్య యజుర్వేద్ కుమారనామ్నస్య వెంకటరమణనామ్నస్య ఆనందమ్మానాం సహకుటుంబానాం సంగమగోత్రస్య మధుసూదనామ్నస్య పద్మావతినామ్నస్య హరిప్రసాదనామ్నస్య మంజులానామ్నస్య గగనానామ్నస్య చంద్రప్రకాశాన్ని దోషణం దేవిశానం సహకుటుంబానాం బేడిబాలగోత్రస్య అమరేంద్ర రెడ్డినామ్నస్య లింగారెడ్డినామ్నస్య వసుమతినామ్నస్య విజయ భాస్కరనామ్నస్య హరిప్రియ ధన్విరెడ్డి గంభీరెడ్డి సహకుటుంబానాం ఎనిసెట్లగోత్రస్య కిరణ్ కుమారనామ్నస్య మాధవీనామ్నస్య చిన్మయత లింగన్నం సుభద్రనం సహకుటుంబానాం భాగరగోత్రస్య లింగన్నామ్నస్య లావణ్యనామ్నస్య సంజనాంత మణిహాసం సహకుటుంబం చండేశ్వరగోత్రస్య వివేకానంద లీలావతినాంత విక్రాంతనామ్నస్య పద్మేంద్ర మనస్వినం హరిశీలం సహకుటుంబానాం వేణువల్లగోత్రస్య మాధవీనం సహకుటుంబానాం శేఖరం సరళితనం దీక్షానం సహకుటుంబానాం కపిల మహర్షిగోత్రస్య రాజేశ్వరం పుష్పనం అభిషేకం సుదీప్రియం సహకుటుంబానాం మాత్రేగోత్రస్య వెంకట గోపాల కృష్ణమూర్తి సత్యనారాయణ వెంకట సూర్య అచ్యుతనం సభ నీలహరిపీఠం సహకుటుంబం మార్కండేయగోత్రస్య శ్రీనివాసనామ్నస్య మాలతినామ్నస్య రశ్మికానం సహకుటుంబానాం వసుంధరగోత్రస్య సాయినాథనం మాధవనం సహకుటుంబం కళాంగోత్రస్య ధర్మేంద్రణ శోభనం సరస్వతం రాజకరం సహకుటుంబానాం పైడిపాలగోత్రస్య వరసాయి కృష్ణనామ్నస్య వెంకటరమణనామ్నస్య దుర్గా లక్ష్మీనామ్నస్య మణికంఠనామ్నస్య నాగలక్ష్మీనం సహకుటుంబానాం భార్గవరసోదరస్య వంశీకృష్ణ లలితానం సహకుటుంబానాం కదపసోదరస్య పట్టాభిరామరణామ్నస్య బాలసరస్వతీనాం రవికుమారనామ్నస్య లక్ష్మీనాం ఆదిత్యరామ్నాం సహకుటుంబానాం. रेचर्लगोत्रस्य अरसेनांस ललितानांस वरुणकुमारं तरुणांस वन्दनां सहकुटुम्बं अक्षन्द्रगोत्रस्य सुब्रह्मण्यनांस पल्लवीनांस नव्यश्रीणां साईश्रीणां सहकुटुम्बानां विनाकलगोत्रस्य श्रीनिवासान्यस्य दिव्यानांस वरुणतेजनां सहकुटुम्बानां चण्डीश्वरगोत्रस्य अशोकान्यस्य वेङ्कटलक्ष्मी प्रेमादानान्यस्य राहुलां राकेशं श्यामलं निर्मलकुमारं दिवाकरं मणिकरं सहकुटुम्बानां बसवेश्वरगोत्रस्य रमेशकुमारस्य सुवर्णं कार्तिकं सहकुटुम्बं तुमेन्द्रगोत्रस्य कृष्णयानन्दस्य निर्माण शिवानन्दस्य सहकुटुम्बानां मात्रेयगोत्रस्य आदित्यनाथ निहारिकरं सहकुटुम्बं चेगोटगोत्रस्य श्रीधरेड्डानस्य कृष्णलक्ष्मणस्य सन्तोषरेड्डि देवशेट्टं सहकुटुम्बगोत्रस्य महेन्द्रयादनन्दस्य उमारण्यं श्रीहानं साईशरणं मनुष्यं मल्लिकार्जुनं पद्मानं सहकुटुम्बानां कौशिकगोत्रस्य लोकपर्व सङ्गीतकुमारं हिमानं लियांसं सहकुटुम्बं श्रीवत्सगोत्रस्य सूर्यकुमारं शशानन्दं महादेवं सन्दीपं सहकुटुम्बानां सनातनगोत्रस्य पालायनं जनाभवनान्यस्य आनन्दान्यस्य सौजन्यानान्यस्य धनश्रीलक्ष्मणान्यस्य मङ्गलश्रीलक्ष्मणं सहकुटुम्बानां वेदरसगोत्रस्य रामकृष्णान्यस्य सीतालक्ष्मणान्यस्य श्रीलक्ष्मणम् अन्नपूर्णानं सहकुटुम्बानां आनन्द आर्यगोपालगोत्रस्य वेङ्कटस्वामिनान्यस्य पद्मावतीनान्यस्य नित्यस्य मायित्री संयमन एकप्पानं सहकुटुम्बानां मन्दुष्वस्य रत्न आदेशनं सहकुटुम्बानां अक्षरगोत्रस्य नरसिंहनान्यस्य स्वप्नानान्यस्य लक्ष्मीकान्तनान्यस्य हेमन्तनान्यस्य लक्ष्मीसायनं शारदानं सहकुटुम्बानां वेण्डिदेवगोत्रस्य वेङ्कटरेड्डान्यस्य श्रीदेवीनां मन्वितनं सहकुटुम्बं देशगोत्रस्य राघवेश्वररावणान्यस्य रमादेवीनान्यस्य रविकिशन् प्रियादेवी नन्दनागशासनं सहकुटुम्बं नन्दगोत्रस्य वेणुमाधवान्यस्य मोहिनीचन्द्रान्यस्य ललितसहस्रणं नेत्रसहस्रणं सहकुटुम्बं अनन्तश्वरस्य श्रीनिवासान्यस्य मन्दिरान्यस्य साईकृष्णमखिलानं सहकुटुम्बानां काशीपुरुषगोत्रस्य निखिलं अनुचरं सहकुटुम्बानां पालपलगोत्रस्य महेन्द्रेण्डं गीतनं ऋषिकरणं सहकुटुम्बं चण्डोलगोत्रस्य रवीनान्यस्य राजकानं सविलासं वीरासं लक्ष्मणं सहकुटुम्बानां शिवगोत्रस्य शङ्करराजन शैलजन ओङ्कारराज शिवनं सहकुटुम्बं पुणिकरगोत्रस्य वेङ्कटनारायणस्य सतीश अविद्रण इन्द्रश्रीणं मोहनं सहकुटुम्बानां बैडिपालगोत्रस्य कोटवीरवेङ्कट सत्यनारायणं श्रीलक्ष्मणं साहित्यगोत्रस्य वेङ्कटतेजनं सहकुटुम्बानां नागेश्वरगोत्रस्य श्रीनिवासान्यस्य स्वातिरणिनन्द्यस्य शिखानं सच्चिकानं सहकुटुम्बं सत्यग्रन्थगोत्रस्य पाण्डुकटं नागरिकाणां योगाचरणं च पाण्डुनां च भाग्यमानं सहकुटुम्बं नक्षत्रगोत्रस्य दीक्षाभाजनं सत्यमानं सहकुटुम्बं शान्तकुमारं साईकुमारं स्वातिनं सहकुटुम्बानां कार्यगोत्रस्य श्रीनिवासान्यस्य वसन्तनान्यस्य निहितनान्यस्य नितिनसायिनं सहकुटुम्बानां गणापरमगोत्रस्य सायुनान्यस्य लक्ष्मीनान्यस्य हेमन्द्रप्रसादनान्यस्य नन्दिनीनान्यस्य साईगिरिधरं सङ्गीतनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य पार्वतीनान्यस्य वेङ्कटेशनान्यस्य मञ्जुलानान्यस्य लक्ष्मीरचनं सहकुटुम्बानां पशुपलगोत्रस्य स्वप्नानान्यस्य नागचन्द्रनं नितिनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वेङ्कटकृष्णमणिन्द्रनान्यस्य अञ्जनीविजयकृष्णकुमारनान्यस्य विष्णुतेजकार्तिकनां सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीप्नांस्य पद्मावतीनान्यस्य वासन्तीनान्यस्य बालमहेशं सहकुटुम्बानां यण्डमहर्षिगोत्रस्य विनोदनं सरितानां सहकुटुम्बानां उपनेलगोत्रस्य राजेन्द्रनान्यस्य धीरनान्यस्य ओङ्कारनान्यस्य अर्चनानान्यस्य सहकुटुम्बानां श्री भगवदाग्नेय भगवद्विद्यारम्भसन्ध्यं सायुज्यं देवीपोषणदेवता पूजान्तकरस्य ध्यानं महालक्ष्मी च विद्महे विष्णुमत् धीमहि तन्नो लक्ष्मी प्रचोदयात् ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थम् अक्षतां समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आसनं शुद्धोदयस्नानं समर्पयामि यज्ञोपवीतार्थम् अलङ्करणार्थम् अक्षतां समर्पयामि हेमार्थ नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये। ओम भगवते नमः विकृत्य नमः विद्याय नमः श्रद्धाय नमः भगवत्यै नमः श्रव्य नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः सुजय नमः स्वाहाय नमः स्वधाय नमः स्वधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्म्याय नमः नित्यपुष्टाय नमः विभावर्त्य नमः आदित्य नमः नित्य नमः कीर्त्याय नमः वसुधाय नमः वसुधाय कमलाय नमः गान्धाय नमः कामाक्षे नमः लोकशोकविनाशिन्ये नमः धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षे नमः पद्मसुन्दर्ये नमः पद्मोद्भवाय नमः पद्ममुक्षे नमः पद्मनाभप्रियाय नमः पद्ममालाधराय नमः देव्यै नमः पद्मिन्ये नमः पद्मगन्धिन्ये नमः पुण्यगन्धाय नमः सत्प्रसन्नाय नमः प्रसादाभिमुख्याय नमः प्रभाय नमः चन्द्रवदनाय नमः चन्द्राय नमः चन्द्रसहोदराय नमः चतुर्भुजाय नमः इन्दिराय नमः इन्दुसीताय नमः आह्लादिरण्याय नमः पूष्याय नमः शिवाय नमः शिवगत्ये नमः सत्याय नमः विमलाय नमः विश्वरण्याय नमः दारिद्र्यनाशिन्ये नमः प्रीतिपुष्करिण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः दुर्णय वरावहनेश्वर्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः धनधान्यगत्ये नमः सिद्धये नमः श्रेणसौम्याय नमः नृपवेशनरानन्दाय नमः वरलक्ष्म्यै नमः वसुप्रदाय नमः हिरण्यप्रागाराय नमः समुद्रतनयाय नमः धियाय नमः मङ्गलादेव्याय नमः विष्णुवक्षस्थलस्थिताय नारायण नमः शिवाय नमः दारिद्र्यनन्दिने सर्वोपद्रवनाशिने महाकाल्याय नमः ब्रह्मा विष्णुद्वारं भुवनेश्वरं श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम्। ओम धूपोऽयं प्रतिपदं धूपमाग्राभ्यां साक्षात् दीपदस्य नैवेद्यम् ओं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः। पादरक्षालयं शुद्ध आचमनं ताम्बूलादं मुख्यताम्बूलप्रियं कर्पूरनीराजनम्। ओम नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। ओम मंत्रपुष्पं ओम राजाधिराजाय कृते दाहिने नमो वयं वै श्रवणाय कुर्महे कामाङ्कामकामायमः शङ्कामेश्वरो वै श्रवणो तदातुः कुबेराय वै श्रवणाय महाराजाय नमः। ओं तद्ब्रह्म ओं तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुरोगमं तच्चरति भूतेषु गुहायां विषमुदिशत्वं यज्ञास्वं विचकास्वं इन्द्रस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिताप आपोज्योतिरसमृतं ब्रह्मभूर्भुवस्सर्वमेधानसर्वविद्यानां ईश्वरसर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिव मे अस्तु सदा शिवं वेदसुवर्णदिव्यं मन्त्रं प्रत्यक्ष नमस्कार साष्टाङ्ग नमस्कार अपराध नमस्कार पूजां समर्पयामि।